ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षड्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनं। Practice श्लोकास् 1 to 5. इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम्। इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम्। कुम्भोद्भूतिः संभृतक्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम्। कुम्भोद्भूतिः संभृतक्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वाथैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्यम्। दुग्धाम्भोदे मध्यभाजि त्रिकूटे क्रीडन् शैले यूथभूयौ वशाभिः सर्वान् जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः। दुग्धाम्भोदे मध्यभाजि त्रिकूटे क्रीडन् शैले यूथभूयौ वशाभिः सर्वान् जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः। स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदा न प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्यां यूथैः सार्धं
यूथैः साधन् त्वत्प्रणुन्नोभिरेमे स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदा न प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्यां यूतैः सार्धं त्वत्प्रणुन्नोभिरेमे हुहुस्तावद् देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैणं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषि स्वकानां हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैणं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषि स्वकानां हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैणं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषि स्वकानां. श्लोकास् 1 to 5 practice. राम राम.